विद्या सत्यं सत्यं वरानने। एषा सा वैष्णवी माया विद्या यत्नेन गोपयेत्। ब्रह्मास्त्रदेवतायाश्च हृदयं परिकीर्तितम् ब्रह्मास्त्रं त्रिषु लोकेषु दुष्प्राप्यं त्रिदशैरपि। गोपनीयं प्रयत्नेन न देयं यस्य कस्यचित् गुरुभक्ताय दातव्यं वत्सरं दुःखिताय वै। मातृपितृरतो यस्तु सर्वज्ञानपरायणः तस्मै देयमिदं देवी बगला हृदयं परम्। मातृपितृरतो यस्तु सर्वज्ञानपरायणः तस्मै देयमिदं देवी बगला।